अस्तु मान्यः मङ्गलाचरणं कुर्मः। ॐ विश्वानि देव सवितर्तुरितानि परासुव यद्भद्रं तन्न आसुव वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् रौद्रारहन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवम् रोष्टुयमानोऽप्यगुणो विभुर्विजयते तम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे तत्र षोडशः पाठः गतपाठः प्रवृत्तः। अस्मिन् षोडशे पाठे तत्र आदौ तावत् अनुपसर्गात् इत्यादि सूत्रस्य अनुपसर्गात् लिम्पबिन्दुधारिपारे वेद्युतेति जायते वेद्युतेति चेति साति साहिभ्यश्च अस्य सूत्रस्य अवशिष्टानि उदाहरणानि अपि विचारितानि। यथा शहमर्षणे चुरादिः भवति अयं हेतुमण्यन्तोऽपि गृहीतुं शक्यः तस्मात् साहयः इति रूपं भवति। अनुपसर्गात् किं प्रलिपः इति प्रत्युदाहरणं दृष्टम्। ततः वार्तिकं पठितं नौ लिम्बेर्वाच्यः इति निलिम्बाः देवाः इति उदाहरणं शप्रत्यये परतः शेमुचादिनम् इत्यनेन च नुमागमं कृत्वा साधितम्। ततः वार्तिकं पठितं गवादिषु विन्देः संज्ञायाम् इति गोविन्दः इति रूपं तत्र साधितं। गो इति उपपदे विदधातोः शप्रत्यये गोविन्दः इति रूपं साधितं। विशिष्टा च व्युत्पत्तिः अस्य शब्दस्य दृष्टा। ततः अरविन्दम् इत्यपि रूपं साधितं। तदनन्तरं ददाति दधात्योर्विभाषा इति सूत्रं पठितं। दाधातोः धाधातोः च विकल्पेन शप्रत्ययः भवति इति अस्य सूत्रस्य अर्थः दृष्टः। ददः दधः इति रूपद्वयं साधितम्। पक्षे तु णप्रत्ययः अग्रे वक्ष्यते तेन दायः धायः इत्यपि रूपं भवति इत्यपि विचारितम्। ततः अनुपसर्गात् इति अत्रापि अनुवर्तत एव। अतः प्रदः प्रधः उपसर्गपूर्वकात् शप्रत्ययः न भवति तत्र अच् प्रत्यय एव भवति कप् प्रत्ययः एव भवति। अतः प्रदः प्रधः इति रूपद्वयं सिद्धं भवति इति पठितम्। तदनन्तरं ज्वलिति कसन्तेभ्यः णप्रत्ययः भवति इति अग्रिमसूत्रेण पठितम्। सूत्रे इति शब्दः आद्यर्थः भवति इत्युक्तं ज्वलादिभ्यः कसन्तेभ्यो वाणः स्यात्। नाम ज्वलादयः ये सन्ति कसन्ताः तेभ्यः विकल्पेन णप्रत्ययः भवति इति पठितम्। यस्मिन् पक्षे णप्रत्ययो न भवति तस्मिन् पक्षे अच् प्रत्ययः भवति इति च तत्र दृष्टम्। ज्वालः ज्वलः चालः चलः इति इमानि उदाहरणानि
इमानि उदाहरणानि दृष्टानि। अनुपसर्गात् इत्यस्य सम्बन्धः प्रकृतेः भवत्येव इति कारणतः उदुपसर्गपूर्वकात् ज्वलधातोः तत्र णप्रत्ययः न भवति, अच् एव भवति, अतः उज्ज्वलः इति रूपं सिद्धं भवति। ततः तनोतेरुपसङ्ख्यानम् इति पठितं, नाम णप्रत्ययस्य तनधातोः अपि उपसङ्ख्यानं नाम वचनं कर्तव्यम् इति पठितम्। इह अनुपसर्गादिति विभाषा इति च न सम्बध्यते इति तत्र उक्तम्। अवतनोति इति अवतानः, अवतानः इति प्रयोगश्च तत्र साधितः। एतावान् विषयः गते पाठे अस्माभिः पठितः। नमस्कारं महोदय। आं महोदय। नमो नमः। केचन प्रश्नाः सन्ति, पृच्छामि वा अधुना? आमां शक्यते। अस्तु। किमस्ति पूर्वस्मिन् शब्दः कक्षायाम् न श्रूयते वा? अधुना सम्यक् अधुना सम्यक् श्रूयते वा? आम्। अस्तु। अनुपसर्गाद् इत्येव इत्यस्य प्रदः प्रदः इति अस्ति किल, तत्र किमर्थं शप् प्रत्ययः न भवति? यतोहि उपसर्गः अस्ति। अनुपसर्ग श प्रत्ययः एव भवति इति तु उक्तं भवता, न श प्रत्यय न न भवति इति उपसर्गः अस्ति इति कारणात् श प्रत्ययः न भवति। अपि च तत्र अच् प्रत्ययः भवति वा तत्र? कप्रत्ययः भवति आतश्चोपसर्गे इत्यनेन। ओक्का प्रत्यय, परन्तु तत्र शप् किमर्थं न भवति इति पूर्वस्मिन् उदाहरणे तु शप् प्रत्ययः तत्र ददः दधः इत्यस्मिन् आ, जुहोत्या। शप्रत्ययः शप्रत्ययः एव। हा, शप् प्रत्ययः भवति न, शप् इत्यस्मिन् श्लौ इति कारणात् तत्र जुहोत्यादिभ्यः श्लू इत्यनेन श्लौ इति भवति। श्लुः इति भवति, ततः द्वित्वादिकं भवति। हा सत्यं, परन्तु अत्र किमर्थं न भवति? उपसर्गः अस्ति इति कारणात् वा किमपि कारणमस्ति वा तत्र? आम्, यतोहि अनुपसर्गात् इत्यस्य अनुवृत्तिः अस्ति खलु, अत्रापि अनुपसर्गात् लिम्पविन्दधारि इत्यादि सूत्रतः सत्यं। अत्र नाम कर्त्रार्थे तिङ्क्षित् सार्वधातुकं नास्ति इति कारणात् कप् प्रत्ययः अस्ति इति कारणात् वा? इव तत्र एतद् अ, नैव सूत्रे एव उक्तम् अस्ति खलु। न, सूत्रे तु किमपि न उक्तं किल। सूत्रे किमुक्तं? ददाति दधातोः विभाषा इति उक्तम्। ददाधात्योर्विभाषा इति सूत्रं प्रति एव तस्य वृत्तिं यदा भवती पठति अस्तु। तत्र क्षः स्यात् ततः तदनन्तरम् उक्तम् अनुपसर्गादित्येव, अर्थात् हा अनुपसर्गात् हा लिम्बविन्द इत्यादि सूत्रात् अनुपसर्गात् इति अनुवर्तते। नाम तत्र हा दा धातोः धा धातोः च शप् प्रत्ययः तदा एव भविष्यति यदा उपसर्गः न भविष्यति। यदि तु उपसर्गः प्रयुक्तः तदा शप् प्रत्ययः न भविष्यति इति भावः। अस्तु, तदपि अस्ति। एवमपि वक्तुं शक्नुमः वा तत्र श प्रत्ययः भवति इत्युक्ते सार्वधातुकप्रत्ययः अस्ति इति कारणात् तत्र शप् मध्ये विकरणप्रत्ययः आगच्छति। अत्र तु श प्रत्ययः नास्ति इति कारणात् तत्र शप् मध्ये न, विकरणप्रत्यय मध्ये न आगच्छति इति वक्तुं शक्नुमः वा? सार्वधातुक प्रत्ययः अस्ति न, श इति तिंशित् सार्वधातुकम् इति न, श सार्वधातुकप्रत्ययः अस्ति। कर्त्रार्थे तत्र तु शप् मध्ये आगच्छति, परन्तु अत्र श एव न भवति इति कारणात् क प्रत्ययः भवति इति कारणात् तत्र सार्वधातुकप्रत्ययः नास्ति इति कारणात् तत्र शप् मध्ये न आगच्छति। आम्, प्रत्युदाहरणं यदस्ति प्रदः प्रधः इत्यत्र, सत्यं सत्यम्। तत्र अस्तु। कप् प्रत्ययस्य असार्वधातुकत्वात्, अ, असार्वधातुकत्वात्, अ, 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 अ,
हा तदपि। शपु इति विकरणं न भवति। हा अस्तु, समीचीनं, तदेव मम प्रश्नः अस्ति अत्र। अस्तु, द्वितीयः प्रश्नः अस्ति, सन्तेभ्यो नः इत्यस्मिन् तत्र ज्वल् इति धातु तत्र पचादिगणे कुत्र अस्ति? तत्र पचादिगणे नास्ति न महोदय। प्रत्युदाहरणे उच्यते वा, कस्मिन् उदाहरणे उच्यते? ज्वलति सन्तेभ्यो प्रथमः उदाहरणमेव तत्र पचादिगणे आम्, अस्ति इति पक्षे कारणात्। अच्, पक्षे अच् इति उक्तम् एव। हा अस्तु, तर्हि तत्र नन्दिग्राहि पचादिभ्यो ण्युनि ञचः इति सूत्रेण अच् भवति इति उक्तम्। आम्, यतोहि तत्र पचादिगणे अस्ति, परन्तु पचादिगणे तु नास्ति न ज्वल् धातु। आम्, अत एव अस्माभिः तत्र विस्तरेण पठितमासीत् यत् पचादिगणः आकृतिगणः अस्ति। ओ एवम्, ओके ओके, अस्तु। नाम हा हा तत्र प्रयोगानुसारं लक्ष्यानुरोधेन वा तत्र हा, अस्माभिः अन्येषामपि धातूनाम् अन्तर्भावः कर्तुं शक्यते। अस्तु अस्तु अस्तु। अपि च हम्म तत्र हम्म शिवशमरिष्टस्य करे, हम्म करे एतत् कृधातोः अच् प्रत्ययः विहितः। तर्हि कृधातुः अपि पचादिगणे न दृश्यते, अतः सूत्रकारस्य स्वस्य एव व्यवहारः ज्ञापयति यत् हम्म, पचादिगणे तत्र अन्येऽपि धातवः लक्ष्यानुरोधेन अन्तर्भावनीयाः इति। अस्तु अस्तु। तृतीयः प्रश्नः अस्ति तत्र आ, ददाति दधात्योर्विभाषे इत्यस्मिन् पक्षे वक्ष्यमाणः नः इति उक्तं। पक्षे वक्ष्यमाणः नः इत्युक्ते किम् अस्ति महोदय तत्र? धा धातोः विकल्पेन शप् प्रत्ययः भवति खलु। हा सत्यं। तर्हि विकल्पे पक्षद्वयं भवति, एकस्मिन् पक्षे कार्यं भवति, अपरस्मिन् पक्षे कार्यं न भवति। अस्तु। तर्हि यस्मिन् पक्षे णप्रत्ययः न भवति, न इति नास्ति न, तत्र किम् अस्ति? धातोः श प्रत्ययः भवति किल? क्षन्तव्यम्, आमां, यस्मिन् पक्षे शप् प्रत्ययः न भवति ओके तस्मिन् अस्तु। पक्षे णप्रत्ययः भविष्यति, स च प्रत्ययः अग्रे वक्ष्यते, वक्ष्यमाणः अस्ति सः प्रत्ययः इति भावः। एवम्, ओ अस्तु। हम्म। स च स च अस्तु। स्याद्विधासृ इत्यादि सूत्रेण भविष्यति। हम्म, ओके। तत् सूत्रं न वयं न दृष्टवन्तः प्रायः किल, तत् सूत्रं पठितवन्तः वा चतुष्षात्? पठनीयं, वक्ष्यमाणं खलु, अतः पठनीयम्। ओ, पक्षे वक्ष्यमाणः, ओके अस्तु, एवं वा, अस्तु। वक्ष्यमाण इत्यत्र लृट् लकारः अस्ति, भविष्यत्कालविवक्षा अस्ति। हा धातु किमस्ति वच् वक्ष्यमाण? वच् परिभाषणे एतस्मात् धातोः ओके ओके, अस्तु। कर्मणि प्रयोगः अस्ति शानजन्तः। हा हा, वक्ष्यमाणः नः, अस्तु, अग्रे आगच्छति इति कारणात् वक्ष्यमाणः इति उक्तं वा? अस्तु अस्तु महोदय, समीचीनं, धन्यवादः। एतावान् विषयः अस्माभिः गते पाठे पठितः अभूत्। अधुना अस्मत्क्रमे सप्तदशः पाठः पूर्वकृदन्तप्रकरणस्य अस्य आरब्धः भवति। तत्र सूत्रम् अग्रिमं यत् पठनीयं तदस्ति स्याद्यधासृसंस्रवतीर्णवसावहृलिः श्लिशश्च इति। अस्य सूत्रस्य पदच्छेदः द्रष्टव्यः। श्याश्च, श्याश्च, ततः आत् च, वस्तुतः
श्यै इति धातुः विवक्षितः, श्यै इति धातुः, श्या इत्यनेन श्यै इति धातुः विवक्षितः। श्यै धातुः गत्यर्थकः भवति। आच्च इत्यनेन आ इति विवक्षितम् अथवा आकारान्तः धातुः विवक्षितः। व्यधश्च एषः घ इति रूपेण दृश्यते परन्तु घ नास्ति, धकारः एव अस्ति। व्यधश्च, व्यध कश्चन धातुः अस्ति। व्यधः ताडनार्थे धातुः भवति, सः धातुः अस्ति व्यधश्च। ततः आसृश्च, आङ् उपसर्गपूर्वकः सृ धातुः अत्र विवक्षितः गत्यर्थकः, आसृश्च। ततः संसृश्च, सम उपसर्गपूर्वकः सृ धातुः श्रवणार्थकः अत्र विवक्षितः अस्ति सूत्रकारेण। ततश्च अतीण च, अति उपसर्गपूर्वकः इण धातुः अत्र विवक्षितः अस्ति सूत्रकारेण। इण धातुः गत्यर्थकः भवति इति वयं जानीमः। ततः अवसाश्च, अव उपसर्गपूर्वकः शो, शो एतस्य धात्वादेशः स इति कृत्वा सो भवति। तत्रापि ओकारस्य आकारं कृत्वा आ इति लभ्यते। मूलतः अत्र धातुः भवति शो अन्तकर्मणि, अव उपसर्गपूर्वकः शो धातुः विवक्षितः अस्ति। ततः अवहृश्च, अव उपसर्गपूर्वकः हृ धातुः अत्र विवक्षितः अस्ति। हृ धातुः हरणार्थकः, प्रियहरणि। लिहश्च, लिह आस्वादने इति धातुः भवति, लिह आस्वादनार्थे। श्लिषश्च, श्लिष आलिङ्गने अर्थे भवति अत्र धातुः। श्वसश्च, श्वस प्राणनार्थे, प्राणनं नाम श्वासं यत् स्वीकुर्मः वयं, येन अस्माकं प्राणाः प्रचलन्ति, तादृशे अर्थे श्वस धातुः च भवति। एवम् अस्य मया इतरेतरयोगद्वन्द्वपरतया विग्रहः प्रदर्शितः। च इति तु अव्ययं भवति। आम्, स्याद्व्यधासृसंस्रवतीर्ण वसावहृलिः श्लिषः, श्लिषश्वसाः समाहारद्वन्द्वः भवति। पञ्चमी विभक्तेः एकवचनं च भवति। च इति तु अव्ययं भवति इति उक्तमेव। ज्वलिति कसन्तेभ्यो णः इत्यस्मात् सूत्रात् अत्र णः इति अनुवर्तते। ततः धातोः प्रत्ययः परश्च एते अधिकाराः अत्र सम्बध्यन्ते। सूत्रस्य अर्थं पश्येम। किमुच्यते? वस्तुतः सामान्यः अर्थः तु एष एव, एतेभ्यः धातुभ्यः ये धातवः अत्र परिगणिताः। कति परिगणिताः? गणनं कुर्मः। श्यै, आकारान्ताः च धातवः ये केऽपि भवन्ति ते व्यध, आङ्पूर्वकः सृ, सम्पूर्वकः सृ, अतिपूर्वकः इण्, अवपूर्वकः शो, पुनः अवपूर्वकः हृ, लिह, श्लीष, श्वस्, एते एकादश प्रकारकाः अथवा एकादश धातवः अत्र ये परिगणिताः तेभ्यः प्रणप्रत्ययः भवति इति कथयति। श्यैं प्रवृत्तिभ्यः
नित्यं णः स्यात् एकक्षणम् अन् नाम श्यैन् प्रभृति येषां नाम श्यैन् धातुः आरम्भे अस्ति येषां केषां ये अत्र सूत्रे सन्ति पठिताः तेभ्यः नित्यं णप्रत्ययः भवति इति अर्थः। समीचीनम्। अग्रे पश्यामः। सिद्धान्तविषयः कश्चन उच्यमानः अस्ति। श्यैनः अवस्यतेश्च आदन्तत्वात् सिद्धे पृथक् ग्रहणम् उपसर्गे कं बाधितुम्। एतस्याः पङ्क्तेः अर्थः अवगन्तव्यः। पश्यन्तु, प्रथमः धातुः श्यैङ् इत्युक्तः। एतस्य धातोः किञ्चित् दर्शनं कुर्मश्चेत् विषयः सुस्पष्टः भविष्यति। श्यैन् गत्यर्थकः। अपि च अधुनैव वयम् अत्र यदा प्रक्रियाम् अग्रे करिष्यामः तदा धातुः भवति एषः श्यै। अस्य ऐकारस्य स्थाने आतो लोपे इति च इत्यनेन आकारान्तादेशः भवति। श्या इति आदेशोपदेशेषिति इति कारणात् वा महोदय? मया किमुक्तं महोदय? अहं न श्रुतवती, क्षन्तव्यम् अतः एव तत्र पृच्छन्ती अस्मि। मया प्रायः दोषेण आतो लोपे इति च इति उक्तं वा? न न तन्न तन्न न न आदेश जानामि। उपदेशे च। आत्मलोपे इति उक्तवान् आचार्य। तर्हि सः दोषः दोषेण उक्तम्। अस्तु अस्तु, अहमेव तत्र चिन्तितवती तत्र मया दोषेण श्रुतं वा इति। नैव नैव नैव। सः मम दोषः, अवश्यं सः मार्जनीयः। आदेश उपदेशेषिति इत्यनेन आकारान्तता भवति। नाम यः धातुः अस्ति श्यै इति, तस्य ऐकारस्य स्थाने आकारः जायते। एवमेव मध्ये मया उक्तं यदा विग्रहः कृतः अव उपसर्गपूर्वकः शो धातुः अपि पठितः अस्ति। तस्य धात्वादेशः स इत्यनेन सो इति भवति। अवसो। ततः अत्रापि आदेच उपदेशेषिति इत्यनेन ओकारस्य आकारादेशः जायते। तर्हि यदा शै धातुः अपि अव उपसर्गपूर्वकः शो धातुः अपि आकारान्तः सम्पद्यते एव खलु आदेच उपदेशेषिति इत्यनेन। तर्हि अनयोः सूत्रयोः क्षन्तव्यम्, अनयोः धात्वोः सूत्रे पृथक् पाठस्य अपेक्षा एव नास्ति। किमर्थम्? यतः सूत्रे उक्तं स्यात् आत्, नाम सूत्रे आकारान्तेभ्यः धातुभ्यः अपि तत्र णप्रत्ययः उक्तः एव अस्ति खलु। तत्र पश्यन्तु, श्या आत् व्यध आसृ संसृ अतीर्ण अवसा अवहृ लिह श्लिष श्वस, अयमेव विग्रहः मया दर्शितः आसीत्। आत् नाम आकारान्ताः ये केऽपि धातवः सन्ति ते। तर्हि श्यैङ् इति धातोः अव उपसर्गपूर्वकस्य सो इति धातोः आदेच उपदेशेषिति इत्यनेन सूत्रेण आकारान्तता लभ्यते एव खलु। अतः अनयोः आकारान्तत्वात् णप्रत्ययः सूत्रे आद्ग्रहणसामर्थ्यादेव खलु सेत्स्यति। पृथक्तया अनयोः ग्रहणं किमर्थम्?
इत्यस्ति पूर्वपक्षः। एषः पूर्वपक्षः यदि अवगतः तर्हि समाधानमपि अवगतं भवति यत् मूले उच्यमानमस्ति ग्रन्थकारेण तदेव कथयति। श्यैङः अवस्यतेः, अवस्यतेः नाम अव उपसर्गपूर्वकात् सो धातोः ष्टिपानिर्देशः कृतः अस्ति। श्यैङः अवस्यतेश्च आदन्तत्वादेव सिद्धे, नाम सूत्रे आदग्रहणं कृतं तत्कारणतः एव अत्र सिद्धः भवति प्रत्ययः। पृथग्ग्रहणं नाम श्यैङ् अपि च अवसो इति अनयोः धातयोः पृथग्ग्रहणं किमर्थं कृतमस्ति इति चेत् उपसर्गे कं बाधितुं, नाम यदा एभ्यः उपसर्गः प्रयुक्तः भविष्यति, अतः एभ्यः धातुभ्यः पूर्वं यदा उपसर्गः प्रयुक्तः भविष्यति तदा कप्रत्ययस्य बाधः भवतु तदर्थम् अस्ति इति भावः। तर्हि सः कप्रत्ययः कं बाधितुं नाम कप्रत्ययं बाधितुम् इति भावः। तर्हि सः कप्रत्ययः केन प्राप्तः भवति इति चेत् सूत्रं पूर्वं पठितम् आतश्चोपसर्गे इति। उपसर्गे उपपदे सति आकारान्तात् धातोः कप्रत्ययः भवति इति अस्माभिः सोदाहरणं तत् सूत्रं पूर्वं पठितम्। इदानीं शेङ् धातोः अपि उपसर्गः यदा प्रयुक्तः भविष्यति, सो धातोः अपि पूर्वं यदा उपसर्गः प्रयुक्तः भविष्यति तदा तत्र कप्रत्ययस्य प्रवृत्तिः भविष्यति। कप्रत्यये सति तु अभीष्टं रूपं नैव लप्स्यते। अर्थः यद्यपि समानः स्यात्, णप्रत्ययस्य कप्रत्ययस्य च कर्तृर्थः एव स्यात्, परन्तु इष्टं रूपं नैव लप्स्यते। कप्रत्यये सति इष्टं रूपं कथं न लप्स्यते इति वयम् अचिरेण ज्ञास्यामः। परन्तु ततः पूर्वं प्रकृते अनयोः धात्वोः सूत्रे किमर्थं पाठः इति विषयः अस्माभिः ग्रन्थकारेण मूले उच्यमानेन सिद्धान्तेन स्पष्टतया ज्ञातव्यः। अतः कप्रत्ययस्य बाधनाय अनयोः धातोः पाठः प्रकृते कृतः वर्तते। आदन्तत्वात् सिद्धिः जायते चेदपि यदि अनयोः पृथक्तया ग्रहणं न कृतं स्यात् तर्हि आकारान्तेभ्यः धातुभ्यः णप्रत्ययः स्यादिति सत्यम्। परन्तु यदा उपसर्गः स्यात् उपपदभूतः तदा आकारान्तेभ्यः विशेषविधानसामर्थ्यकारणात् आतश्चोपसर्गेत्यनेन कप्रत्ययः स्यात् तन्मा भूते तदर्थम् अनयोः अत्र पाठः सूत्रकारेण कृतः वर्तते इति भावः। णप्रत्यये सति इष्टं रूपं लभ्यते, कप्रत्यये सति इष्टं रूपं न लभ्यते इति तु चर्चयिष्यते, इति तु रूपसिद्धिवेलायाम् अवलोकयिष्यते। परन्तु एतावत्पर्यन्तं द्वयोः धात्वोः पाठप्रयोजनं यदुक्तम् एतया सिद्धान्तपङ्क्त्या सा पङ्क्तिः अवगता वा? महोदय, तत्र अनेन सूत्रेण न प्रत्ययः भवति। स्याद् दीर्घं सूत्रमस्ति किल। हा, तत्र किमर्थं तत्र पुनः तत्र आत् इति उक्तत्वात् शैस् एते धातवः पुनः किमर्थम् उक्तम् इति प्रश्नः आसीत् किल। श्यैन् अतः अपि च अवसो इति हा अवसर्गः सो, ओके, अवयोगः सो अस्तु। तत्र सोयि अन्येषामपि ओके, अन्येषां न भवति वा तत्र श्रू अन्येषां प्रकारान्तरेण न एचः एव खलु आत्वं करोति। एच् हा सत्यं सत्यं क्षम्यताम्। आत् इति उक्तत्वात् आकारान्त धातुभ्यः सर्वे अत्र आगच्छन्ति। हा हा, शै किमर्थं तत्र पुनः शै पृथक्करणं किमर्थम्
धातुद्वयं पृथक् करणं किमर्थम् हम्म। इत्युक्ते अनुपसर्गे खः प्रत्ययः भवति आदौ उपसर्गे इति सूत्रेण तं बाधितुं पृथक्करणं कृतवन्तः इति महोदय भवान् उक्तवान् खलु। अनुपसर्गे दिन उपसर्गे। उप आतश्च उपसर्गे उपसर्गभूत। आतस्तु उपसर्गे हाँ हाँ, सत्यं सत्यं, समीचीनं। आम् आम् स्पष्टम्। आम् आं महोदय। तर्हि तत्र नियमसूत्रं भवति वा? एतत्तु नास्ति वा? नास्ति, न न, नियमः नास्ति, न न, क्षम्यताम्। अनयोः द्वयोः धात्वोः विषये नियमं पश्यन्तु। बहूनां सूत्राणां बहुविधधर्मः भवति। कश्चन सूत्रः एकः एव भवति इति नास्ति। कस्मिंश्चित् अंशे तत् सूत्रं विधिसूत्रमपि भवति, नियमसूत्रमपि भवति। कस्मिंश्चित् अंशे तत् सूत्रं विधिसूत्रमपि भवति, नियमसूत्रमपि भवति, अपवादसूत्रमपि भवति। प्रकृते तु णप्रत्ययः विधीयमानः अस्ति इति कृत्वा विधिसूत्रमपि अस्ति एव। किञ्च शेङ् धातोः अवोपसर्गपूर्वकस्य अवोपसर्गपूर्वकात् सो धातोः च तत्र कप्रत्ययः न भवतु णप्रत्ययः एव भवतु इति नियमं कर्तुम् एतत् सूत्रं नियमसूत्रमपि अस्ति। किञ्च अनयोः आभ्यां द्वाभ्यां धातुभ्यां शेङ् अपि च सो तत्र कप्रत्ययस्यापि बाधं कृत्वा णप्रत्ययः एव भवतु इत्यंशे एषः अपवादः अपि अस्ति। अतः एकमेव सूत्रं बहुविधान् धर्मान् भजते इति भवन्तः अधुना अनुभवन्तः स्युः। आम्, येभ्यः धातुभ्यः नाम सूत्रेव पठितेभ्यः येभ्यः धातुभ्यः अन्यः कोऽपि प्रत्ययः न प्राप्तः तर्हि तदंशे एतत् सूत्रं विधिसूत्रमपि अस्ति एव। तत्र तत्र अन्यः कोऽपि प्रत्ययः प्राप्तः यदि तं प्रबाद्य एतत् सूत्रं तत्प्रबाद्य एतत् सूत्रं प्रवर्तमानं यदि तर्हि एतत् सूत्रम् अपवादसूत्रमपि भवन्ति एव। एवं रीत्या विवेकः करणीयः। अस्तु वा मान्य? आं महोदय, अवगतम्। तर्हि सिद्धान्तः श्रुतः अर्थश्च ज्ञातः। अधुना क्रमशः उदाहरणानि पश्यामः एकक्षणम्। अवश्यायः इत्यस्ति। अव उपसर्गपूर्वकात् अपि च अत्र अयमपि सन्देहः स्यात् भवताम्। सूत्रे तु श्यैङ् इति धातोः पूर्वं तत्र अव उपसर्गः न खलु पठितः। अतः कथम् अवश्यायः इति उदाह्रियते इति चेत् येभ्यः धातुभ्यः पूर्वम् उपसर्गः न पठितः कुत्र सूत्रे तेषां धातूनां विषये उपसर्गसम्बन्धे अनियमः ज्ञातव्यः। नाम तत्र उपसर्गः प्रयोक्तुमपि शक्यते नापि प्रयोक्तुं शक्यते इति भावः। परन्तु अवश्यायः इति प्रसिद्धः प्रयोगः अस्ति वाङ्मये। अस्य प्रयोगस्य अर्थः भवति हिमं स्नो बर्फ्। तत्र वाल्मीकि रामायणे प्रयोगः अपि अस्ति। अवश्याय निपातेन
किञ्चित् प्रक्लिश्नन् शाद्बला। शाद्बलाः ये आसन् ते अवश्यायस्य निपातेन कष्टमनुभूतवन्तः, शैत्यमधिकं जातं स्यात् इति कारणात्। अपि च विश्वप्रकाशाख्ये कोशग्रन्थे अवश्या इति शब्दस्य अर्थः गर्वः इत्यपि उक्तः वर्तते, अभिमानम् इति भावः। तर्हि अव उपसर्गपूर्वकः रूपसिद्धिं दर्शयति। तत्र वाल्मीकिश्लोकः उक्तं न किल महोदय? आम् भवान् पुनः एकवारं वदति वा? तत्र किम् अस्ति? तदहं शब्दकल्पद्रुमे अवश्याय इति प्रयोगस्य व्याख्यायां दृष्ट्वा वदन् अस्मि। अस्तु। अवश्याय निपातेन किञ्चित् प्रक्लिश्नन् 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 एकक्षणं प्रक्लिश्नन् नास्ति, प्रक्लिन् इति अस्ति शाद्वलः। पुनः वदामि, अवश्याय निपातेन किञ्चित् प्रक्लिन्नशाद्बलाः इति क्वचित् अस्ति। कुत्र कस्मिन् रामायणे? वाल्मीकिरामायणमेव स्यात्, किन्तु इतोपि रामायणानि बहुविधानि सन्ति खलु, अतः क्वचित् रामायणे उक्तमिति शब्दकल्पद्रुमकारः कथयति। तस्य अर्थः किम् अस्ति महोदय किमपि वाक्यस्य? अस्ति नाम अवश्यायस्य नाम हिमार्थः हम्म। इति उच्यते खलु। परन्तु शै इति तु गत्यर्थः, गतौ इति अर्थः अस्ति, परन्तु हिमम् इति कथं भवति तत्र अर्थः इति न अवगच्छामि। तदेव नाम शाद्वलः किं भवति? शाद्वलः भवति नूतनतृणाः बाहुल्येन भवति यस्मिन् देशे, सः देशः शाद्वलः देशः इत्युच्यते। अतः ते शाद्वलाः हिमपातेन प्रभाविताः जाताः, अथवा तेषां सङ्कोचः जातः वा, शैत्यम् अनुभूतं वा, अथवा हिमपातेन बहूनि वस्तूनि नाशमपि गच्छन्ति, अथवा बहूनि वस्तूनि वृद्धिमपि गच्छन्ति। यथा गोधूमः अस्ति, अथवा सेवफलानि सन्ति अत्र पर्वतेषु। यावान् अधिकः हिमपातः भवति तावदेव अधिकम् उत्तमरीत्या च अस्माकम् अत्र पर्वतेषु सेवफलं जायते। शाद्वलः भवति नवतृणबहुलदेशः इति अमरकोशे अस्ति। नाम नूतनानि तृणानि यस्मिन् देशे भवन्ति तादृशः देशः शाद्वलः इत्युच्यते। तर्हि अवश्यायते नित्यम् आपद्यते इति व्युत्पत्तिः उच्यते तत्र कल्पद्रुमे। नित्यम् आपद्यते, क्षन्तते, अवश्यायते शैत्यम् आपद्यते, नाम शैत्यम् उत्पादयति, करोति यत् तत् अवश्यायः इत्युच्यते। अतः गत्यर्थकः अस्ति चेदपि कोऽपि क्लेशः नास्ति कर्तृर्थे अत्र णप्रत्ययस्य विधानाय। भवतः पार्श्वे तु अवश्यायः अस्ति वा अधुना महोदय? मत् अधुना 25-30 किलोमीटर् दूरे पर्वतेषु अवश्यायः अस्ति। अग्रिममासे प्रायः डिसेम्बर् 15 तः आरभ्य मत् 10 किलोमीटर् दूरे अपि अत्र अवश्यायः भवति। यत्र अहमस्मि अत्रापि अवश्यायः पतति, परन्तु न तिष्ठति। यथा अधुना पतितं 5 निमेषानन्तरम् अथवा 10 निमेषानन्तरं तद् जलरूपं गृह्णाति, नाम बहु अधिकं न तिष्ठति, तद् किञ्चित् डौन् अस्ति। अस्तु अस्तु। परन्तु शैत्यं तु समानमेव भवति, यथा अवश्यायं यत्र पतति तद्वदेव भवति। अतः अतिसमीपे अहं हिमप्रदेशे एव अस्मि, भवन्तः इत्येव चिन्तयन्तु। मां परितः अवश्यायः विराजमानः अस्ति। अस्तु अवश्यं कदाचित् हिमाचलम् आगच्छन्तु। यद्यपि अस्माकं समग्रं भारतम् अतीव सुन्दरम् अस्ति,
परन्तु अवश्याय प्रदेशस्य तत्र पर्वतेषु अत्र एकः वृक्षः देवदारुवृक्षः इति भवति। काव्येषु अपि तस्य वृक्षस्य बहु सङ्कीर्तनं कृतं भवति। काव्येषु हिमालयस्य सङ्कीर्तनं सर्वत्र अस्ति। पूर्वा परौ तोयनिधिः गाह्य स्थितः पृथिव्याम् इव मानदण्डः इति कालिदासः वदति। तादृशः हिमालयः व्यवस्थाः भवन्ति चेत् जीवनं सरलम् अस्ति, क्लेशः नास्ति। परन्तु व्यवस्थां विना अत्र नागन्तव्यं। नाम तदेव स्वेदकानि उष्णवस्त्राणि सम्यक्तया धृत्वा आवासव्यवस्था च सम्यक्तया द्रष्टव्या। ततः बहु उत्तमम्। अस्तु मान्यः। अस्तु। अच्छा। तर्हि अव उपसर्गपूर्वकः श्यै इति धातुः अस्ति एव अस्माकं पुरतः। तत्र श्यै श्यै इति आदे च उपदेशे शिधि इत्यनेन सूत्रेण आत्वं विधीयते। णप्रत्ययः भवति, तस्य अ अवशिष्यते। ततः णिति प्रत्यये परतः तत्र आदौ युक् चुन् कृतोः इत्यनेन सूत्रेण युक् आगमः भवति, तस्य य अवशिष्यते। एषः कित् अस्ति इति कारणात् आदन्तस्य अस्य अन्तावयवः सन् तिष्ठति। एषः युक् अवश्यायुक् अवश्याय विभक्तिकार्यं कुर्मश्चेत् अवश्यायः इति प्रयोगः सिद्धः भवति। हिमम् इति अर्थः। स्पष्टं स्यात् इति चिन्तयामि। आम्। एवं प्रति इति उपसर्गं यदि योजयेम अत्र, तर्हि प्रतिश्यायः इति उदाहरणं सिद्धं भवति। प्रतिश्यायः नाम पीनसः। पीनसः नाम इन्फ्लुएञ्जा, जुखाम् इति हिन्दी मध्ये वदन्ति। पीनसरोगविशेषः, कफः जायते। यथा अद्य मम अस्ति किञ्चित्, तत्र मम शब्देन भवद्भिः अनुभूयमानं स्यात्। प्रतिदिनं यथा मम वास्तविकः शब्दः न भवति, तादृशः वास्तविकः शब्दः यथा प्रतिदिनं भवति, तादृशः अद्य नास्ति। भवतः अतः आरोग्यं सम्यक् अस्ति किल? आरोग्यं सम्यक् अस्ति, परन्तु प्रतिश्यायः जातः अस्ति। अस्तु। सम्यगेव जातमेव। अवश्यायः अवश्यायः आसीत्, प्रायः प्रतिश्यायः भवति वा? ह्यः अहमत्र समीपस्थं देवस्थानं गतवान्। तदेकः 15 किलोमीटर् किमपि भवति। तत्र अतिसमीपस्थपर्वतेषु अपि अवश्यायः आसीत्। बहु नासीत्, किञ्चित् किञ्चित् समीपात् दृष्ट्वा एव ज्ञायते स्म। परन्तु शैत्यं तु आसीत्। अतः अवश्याये प्रतिश्यायः जातः। अतः पश्यन्तु, सम्यक् समुचिते स्थाने एतद् समुचिते समये एतत् उदाहरणद्वयं मम पुरतः उपस्थितम् अस्ति। साक्षात् प्राक्टिकल् रूपेण, प्रायोगिकरूपेण वाक्यप्रयोगः जायमानः अस्ति। वाक्ये प्रयोगः क्रियमाणः अस्ति। अस्तु, तर्हि किमपि नास्ति। प्रति उपसर्गः यदि उपयुज्यते तर्हि प्रतिश्यायः इति जायते। अस्य तदेव पर्यायशब्दः भवति पीनसः अथवा पीनसरोगः इति। प्रतिश्यायशब्दस्य बहूनि उदाहरणानि तत्र अस्माभिः आयुर्वेदग्रन्थे द्रष्टुं शक्यन्ते। कल्पद्रुमे पश्यन्नस्मि, तत्र चरकसंहितायाः उदाहरणानि दत्तानि सन्ति। सुश्रुते सूत्रस्थाने 45 अध्याये कश्चन श्लोकः पठ्यते। तत्र पार्श्वशूले प्रतिश्याये वातरोगे गलग्रहे अस्य सकारणलक्षणं सम्प्राप्तिश्च यथा। तत्र अस्य कथं कथं लक्षणानि भवन्ति, कथं कथं शरीरप्राप्तिः भवति इति विस्तरेण उक्तमस्ति चरकग्रन्थे। सन्धारणा जीर्णरजोतिभाष्य प्रोध प्रोधर्तु वैषम्य शिरोवितापैः। एतानि कारणानि उक्तानि सन्ति। विषमः शिरसः उपतापः जायते,
अतीव क्रोधः जायते। ऋतुवैषम्यम् एतदपि कारणमस्ति पश्यन्तु नाम अत्रापि तथैव जायमानमस्ति। पूर्वं तु एतावता अत्र घर्मकालः आसीत्, अधुना शीतकालः जायमानः अस्ति, तदापि प्रतिश्यायः भवति। सर्वमस्ति आयुर्वेदग्रन्थे। अतः एवं वयं व्याकरणम् अधीतवन्तः भवामः चेत् आयुर्वेदादीन् ग्रन्थान् अथवा काव्यानि वा पठितुं बहु आनन्दः भवति। किमर्थं? यतः सर्वम् अवगतं भवति। अतः तत्र निदानमपि उक्तमस्ति। निदानं नाम परिहारांशाः अपि उक्ताः सन्ति। अस्तु, अन्यथा आयुर्वेदपुराणम् आरब्धं भविष्यति। प्रकृतम् आगच्छामः। प्रतिश्यायः। इदानीं सूत्रे उक्तं द्वितीयम् अंशं प्रति गच्छामः। आत् इत्युक्तम्, अर्थात् आकारान्तेभ्यः धातुभ्यः अपि णप्रत्ययः भवति इत्युक्तं खलु। दायः धायः इति। इदानीं तां पङ्क्तिं स्मरन्तु, गत्वा पश्यन्तु च। कुत्र? ज्वलिति कसन्तेभ्यो णः, न तत्र न। ददहाति ददहात्योर्विभाषा। अहमेव दर्शयामि। पूर्वस्मिन् कक्षायाम् अत्र उक्तवान् पश्यन्तु, भवता। अत्र पश्यन्तु। पक्षे पक्षे वक्ष्यमाणो णः, सः पक्षेण प्रत्ययः अधुना उच्यमानः अस्ति एतेन। पश्यन्तु, तत् दाउ दा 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 धातुना डुदाय धारणपोषण, क्षन्तव्यं, डुदाय दाने इति धातुः। धा अर्थात् डुधाय धारणपोषणयोः इति धातुः। अतः डुदाय एतस्य दा अवशिष्यते, डुधाय एतस्य धा अवशिष्यते। अतः प्रकृते आदन्तत्वात् णप्रत्ययः भवति। दा धा ततः आतो युक्तन् कृतोः इत्यनेन योगागमः भवति। दाय धाय दायः धायः इति रूपद्वयं सिद्धं भवति प्रकृते। कोऽर्थः? स एव अर्थः। ददाति इति दायः, ददाति इति धायः। तत्र ददाति धात्योर्विभाषा इत्यत्र किं साधितं शप्प्रत्यये सति? ददः दधः। अतः ददः दायः, दधः धायः इति पर्यायशब्दाः भवन्ति। अर्थे भेदो नास्ति, प्रत्यये तु भेदः अस्ति। प्रत्ययभेदकारणात् अनयोः रूपे अपि भेदः अस्ति इति भावः। सम्यक् अवगतं मन्ये? अवगतम्। अस्तु, इदानीम् अग्रे अग्रिमं तत्र धातुं पश्य। व्यध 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 इति अस्ति खलु, तस्य उदाहरणमस्ति व्याधः इति अस्ति। तत्र पश्य, व्याधः इत्युक्ते किमस्ति महोदय? व्यध धातुः यद्यपि ताडनार्थकः अस्ति, परन्तु यः व्यथा, पीडा पीडा इत्यस्मिन् अर्थे अस्ति। व्यथा इति व्याधः नाम तद् हण्टर् अपि भवति। ओ एवम्, ओ व्याधः। अस्तु अस्तु, ओके, सत्यम्। ओके, सः यः यः पीडां दास्यति सः व्याधः, व्यधः दास्यति सः व्याधः भवति वा? हिन्दी तत्र यः ताडने व्यध ताडने इति अस्ति न धातु, अतः तत्र ओके, अस्तु। ताडनमपि किं नाम? ताडनं नाम तडि प्रतिघाते इति धातुः भवति। प्रतिघातः नाम कस्यचित् कृते, कस्यचित् हननं, कस्यचित् कृते पीडादानं, स एव अर्थः अस्ति तत्रापि। एतद् हिन्दी उर्दु भाषायाम् उच्यते शिकारी। संस्कृते अस्य अन्योऽपि पर्यायशब्दः भवति, यथा आखेटकः अथवा मृगयुः, लुब्धकः, मृगवधाजीवः, द्रोहाटः, मृगजीवनः, बलपांशुनः, एतादृश इति एते मेदिनीकोशे तु दुष्टः इत्यपि पर्यायशब्दः अस्ति। व्याधः नाम ताडनं दुष्टः अपि भवेत् प्रायः। सः तु जन्तूनां मारणं करोति किल, अतः तत्र दुष्टः अपि। अतः तथा भवति।
अतः व्यध धातोः णप्रत्ययः भवति व्यध अ ततः णप्रत्ययस्य णित्वात् अत उपधायाः इत्यनेन उपधा वृद्धिः जायते। अतः यकारोत्तरवर्तीयः अकारः तस्य वृद्ध्या आकारः लभ्यते। अतः व्याधः व्याधः विभक्तिकार्ये कृते व्याधः इति रूपं सिद्धं भवति। अद्य भवतां प्रतिपादनं किमपि अस्ति वा? नास्ति अस्तु महोदय। अस्तु, अग्रे पठामः तर्हि। महोदय एकः संशयः, अतो युक् चिन् कृतो इति सूत्रं किं करोति आतो तत्र? युक् चिण् कृतो ओ हा, क्षम्यताम्। आकारान्तः यः धातुः तस्य युगागमः भवति यदा चिण् परतः भवति अपि च कृत् कृत् प्रत्ययः परतः हा, इति एतत् वयं गणितम्। पठितवन्तः प्रायः किल अस्मिन् तत्र कृदन्त पूर्व कृत् प्रत्ययानां कृत्यप्रत्ययेषु पठितः। ओ हा, सत्यं पुनस्मरणं करणीयमस्ति महोदय। आम्। विस्मरणं जायते, सत्यं सत्यम्। अस्तु, पश्यामि। अस्तु, अग्रे पश्यामः। हा, तर्हि अग्रे वक्तुं शक्नोति वा महोदय, भवतः आरोग्यं सम्यक् नास्ति चेत् अत्र? नहीं, मम शरीरे शक्तिः पर्याप्ता अस्ति। अस्तु। परन्तु किञ्चिदिव अवश्याय वायौ प्रतिश्यायः जातः तावदेव। अस्तु अस्तु। अधिकः नास्ति, ईषदेव प्रतिश्यायः अस्ति। तत्तु वस्तुतः पुनः पुनः अपि न भवेत्, परन्तु अत्र अन्तः एव भाव्यं चेत् तथा क्लेशः नास्ति। नाम अस्माकं हिमप्रदेशे यदा कदा बहिः निर्गच्छामः यदि अपि तदा किञ्चित्, अपि च शैत्यम् अधुनैव आरब्धं खलु, यद्यपि किमपि न भवति, परन्तु तद् ह्यः गमनेन किञ्चित् स्वरभङ्गः एव इत्येव चिन्त्यताम्। ईषदेव कफः अस्ति, महान् क्लेशः कोऽपि नास्ति। अस्तु मान्यः, अग्रे सृ पश्यन्तु। सृगतौ आङ्पूर्वः सम्पूर्वश्च। नाम सूत्रे सृ इति धातुः गत्यर्थकः, यद्यपि सृ इति श्रवणार्थकोऽपि अस्ति, परन्तु भट्टोजिदीक्षितमहोदयः कथयति सृ इति धातुः सूत्रे आङ्पूर्वकः पठितः वर्तते, किञ्च सम्पूर्वकः अपि पठितः वर्तते। सम्यक्। अतः अत्र उदाह्रियते, आङ्पूर्वकस्य उदाह्रियते आस्रावः इति। तत्र आम्, स्रावः नाम स्रवति इति स्रावः। आङ् उपसर्गः योजितश्चेत् आस्रावः, परन्तु अत्र आ उपसर्गः अपेक्षितः विशेष ग्रहणसामर्थ्यात्। सूत्रे आङ् उपसर्गः पठितः अस्ति इति कारणात् आङ् उपसर्गः सृ धातुः णप्रत्ययः आसृण, ण एतस्य अ अवशिष्यते आसृ अ। ततः अचुञ्यणिति इत्यनेन अजन्ताङ्गवृद्धिः भवति। नाम सृ एतस्य उकारस्य स्थाने औकारः जायते। अतः आस्रौ अ इत्यवस्थाय तत्र आवादेशः भवति। आस्राव अ, आस्राव विभक्तिकार्ये कृते आस्रावः इति उदाहरणं सिद्धं भवति। आस्रावः इत्युक्ते किम् अस्ति? आस्रावः एतस्य नाम आम् उपसर्गयोजनेन बहुविधः अर्थाः यान्ति मन्यः। सत्यं तदेव। आसमन्तात् नाम परितः अथवा समग्रतया समग्रार्थोऽपि भवति। अथवा स्रावस्य आगमनम् अपि आस्रावः इति वक्तुं शक्यते। ओके, अस्तु। स्रु गत्यर्थकः स्वीक्रियमाणः अस्ति येन, परन्तु आङ् उपसर्गं योजयित्वा सत्यं। अत्र बहुविधः अर्थः गन्तुं शक्यते। आसमन्तात् गतिः अपि आस्रावः भवितुमर्हति। सृ धातुः यदि श्रवणार्थकः स्वीकृतः, परन्तु आङ् उपसर्गपूर्वकादपि अत्र श्रवणार्थोऽपि गन्तुं शक्यते आस्रावः इति। तत्र अ, वेगेन
यस्य श्रवणं भवति अथवा अधिकतया श्रवणं भवति तदपि आस्रावः इति भवितुम् अर्हति। यथा प्रपातः भवति खलु, जलप्रपातः अथवा क्वचित् वृष्टिः जायमाना अस्ति, तर्हि छद्या नाम छदिः भवति खलु, छद् इति उच्यते। ततः जलं नाम यदा समाप्ता भवति, अन्तिमसमये भवति तदा किञ्चित् किञ्चित् जलं स्रवति। गृहं परितः यदि स्रावः जायमानः अस्ति जलस्य, तर्हि आस्रावः इति प्रयोगः तत्रापि कर्तुं शक्यः। सम्यक् मन्ये? आम् महोदय। उत्तमम्। इदानीम् अग्रे संस्रावः इति कथयति, परन्तु अत्र संस्रावः सम्यक् क्रमशः एव कथयन् अस्ति। सम उपसर्गपूर्वकः सृधातुः सम्यक्तया स्रावः संस्रावः इत्यपि वक्तुं शक्यते। सम उपसर्गपूर्वकः अत्र सृधातुः अन्या प्रक्रिया सर्वापि पूर्ववत् भवति। सम एतस्य मकारस्य तेन केन मोनुस्वारः इत्यनेन अनुस्वारः भवति। संस्रावः इति तत्र उदाहरणं सिद्धं भवति। समीचीनम्। अग्रे तर्हि अग्रे अस्ति अत्यायः। अति उपसर्गपूर्वकः इण् धातुः अस्ति इत्युक्तं खलु। अति उपसर्गपूर्वकात् इण् धातोः इ अवशिष्यते। अति इ ण ण एतस्य णकारस्य इति संज्ञा भवति, अ अवशिष्यते। अचोण्यण् इत्यनेन धातोः इ एतस्य स्थाने ऐ इति वृद्धिः भवति। ततः अति ऐ अ इति स्थितिः जायते। इको यणचि इत्यनेन यण् भवति। अति इत्यत्र विद्यमानस्य इकारस्य स्थाने यकारादेशः भवति। अत्य ऐ अ। तदनन्तरम् एचोयवायावः इत्यनेन ऐ एतस्य स्थाने आयादेशः भवति। अत्य आय अत्याय। अतिक्रमणं करोति यः सः अत्यायः भवति। पश्यामः कदाचित्। अतिक्रमणं करोति इत्युक्ते अ, आक्रमणं करोति वा इति अर्थः? आक्रमणं किञ्चित् भिन्नं। यथा अतिक्रमणं नाम उल्लङ्घ्य गमनं। यथा अस्तु अस्तु। वयं मार्गे ड्रैविङ्ग् कुर्मः खलु, तदा ओवर्टेक् कुर्मः, तत् अतिक्रमणं भवति। नाम कस्यचित् स्पीड् यावत् वेगः यावन् वर्तते तद् वेगं तस्मात् वेगात् स्वकीयं वेगम् अधिकं कृत्वा अग्रे गच्छामः, तत् अतिक्रमणम् इत्युच्यते। अथवा मम शरीरे सामर्थ्यमस्ति तत्र 65 kg परिमितं भारम् उत्थापयितुं, परन्तु अहं तु 67 68 परिमितं भारमपि उत्थापयामि, नाम स्वशक्तेः अतिक्रमणं कृत्वा उत्थापयन् अस्मि, तत् अतिक्रमणम् इत्युच्यते। अतः तादृशसन्दर्भेषु तादृशीं प्रक्रियां यदि अहं करोमि अथवा यदि कोऽपि करोति तर्हि सः अत्यायः इति जायते। अत्येति इति अत्यायः कर्तृर्थे खलु प्रत्ययः। अत्येति इति अर्थः। अन्यानि उदाहरणानि अग्रिमे पाठे पश्यामः वा मान्यः? अवश्यं महोदय। कोऽपि किञ्चित् विरामं स्वीकरोतु। चिन्ता न, स्वस्थः। कश्चन प्रश्नः अस्ति चेत् वदन्तु, अन्यथा मङ्गलं कुर्मः। अस्तु तर्हि मङ्गलाचरणं भवतु। ॐ विश्वानि देव सवितद्दुरितानि परासु वा, यद्भद्रं तन्न आसु वा। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरति मन्तोऽष्टुयमानोऽप्यगुणो विजयते तरान्। पूर्वार्धे कथितास्फुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अधिगम्यन्ते क्रियाध्यायगोचरः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य
पूर्वकृदन्तप्रकरणस्यास्य 17 पाठः सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयमादाय पुनरुपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः।